अद्य अस्माकं यात्रायाः द्वितीयः दिवसः। प्रातःकाले शीघ्रम् उत्थाय वयं पुनः कामाख्यामुख्यमन्दिरं पूजार्थं हवनार्थं च गतवत्यः। अनन्तरं वयं चक्रेश्वरमन्दिरं गतवत्यः। एतत् मन्दिरम् अत्यन्तं प्रसिद्धम् अस्ति। देवी सत्याः आत्मत्यागानन्तरं भगवान् शिवः शोकक्रोधयोः वशीभूतः अभवत्। देव्याः शरीरम् अङ्के धृत्वा सः उग्रं ताण्डवम् आरब्धवान्, येन सम्पूर्णं जगत् कम्पितम्। लोकसंरक्षणार्थं भगवान् विष्णुः सुदर्शनचक्रं प्रेषितवान्, येन देव्याः शरीरम् 800 भागेषु विभक्तम्। ते भागाः पृथिव्यां नानास्थानेषु पतिताः। तस्मात् अनन्तरं सुदर्शनचक्रम् अस्मिन् एव स्थले भूमौ पतित्वा लीनम् अभवत्। अतः एषः देशः अत्यन्तं पवित्रः शक्तिसम्पन्नः च अभवत्। अस्मिन् स्थले एव पश्चात् चक्रेश्वरमन्दिरं निर्मितं, यत्र भगवान् शिवः चक्रेश्वररूपेण पूज्यते। एतादृशं दिव्यं पवित्रं स्थलं द्रष्टुं वयं धन्याः स्मः। ततः वयं भूतनाथमन्दिरं, कालीमन्दिरं च गतवत्यः। तदनन्तरम् उग्रतारामन्दिरम् अपि द्रष्टुं गच्छामः। तत्पश्चात् वयम् एकम् अत्यन्तं विस्मयकरं नवग्रहमन्दिरं गतवत्यः। तत्र प्रत्येकः ग्रहः स्वयं शिवलिङ्गः रूपेण प्रतिष्ठितः आसीत्। मन्दिरस्य अन्तः भागः गुहायाम् इव अतीव अन्धकारः आसीत्। अन्ये बहवः विशेषाः अपि सन्ति। पुनर्मिलामः। धन्यवादाः।